महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तुं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अस्तु तर्हि वयं यः अत्र कश्चन विवरणभागः अस्ति। अहं केवलम् उपरि उपरि उक्त्वा गच्छामि, यदा अनन्तरं पुनः सामान्यविषयः अधिकं तत्र शास्त्रं किमपि नास्ति, तत् केवलम् एतत् सूत्रम् इदानीं वयं पश्यामः। एको गोत्रे इति सूत्रं वयं ह्यः आरब्धवन्तः। अपत्यं पौत्रप्रभृतिगोत्रं जीवति तु वंशे युवा, तदनन्तरं पुनः भ्रातरि च जायसि, वान्यस्मिन् सपिण्डे स्थविरतरे जीवति इति चत्वारि सूत्राणि वयं पठितवन्तः ह्यः। एतत् सूत्रमपि वयं दृष्टवन्तः। एको गोत्रे इति सूत्रम्, एको गोत्रे इति सूत्रं वयं दृष्टवन्तः। तत्र एको गोत्रे इति सूत्रे एतदेकं नियमसूत्रमस्ति। किमर्थम् अयं नियमः क्रियते इत्युक्ते, गोत्रे एक एव अपत्यप्रत्ययः भवति। यदा इदानीं वसुधा गोत्रापत्यम् इति आगतः, तदनन्तरं पुनः तस्य युवापत्यम् इति भवति। गोत्रस्य गार्ग्यस्य युवापत्यं गार्ग्यायणः, पुनः गार्ग्यायणस्य अपत्यम् इत्यत्र गार्ग्यायणशब्दात् प्रत्ययः भवति वा? अनन्तरं पुनः गार्ग्यायणस्य पुत्रः, तस्य पुनः अण् प्रत्ययः, अथवा गार्ग्यायणस्य पुनः तस्य किं वदामः युवापत्यम् इत्यर्थे पुनः तस्मात् फक् प्रत्ययः वा, अथवा इञ् प्रत्ययः वा? एवमेवमेवमेवमेवं वयं गच्छामः चेत्, यदा गार्ग्यस्य पुत्रः तस्य एकः प्रत्ययः, गार्ग्यस्य गोत्रापत्यम् इत्यस्य एकः प्रत्ययः, पुनः गोत्रापत्यस्य पुनः युवापत्यम् इति अपरः प्रत्ययः, पुनः युवापत्यस्य पुत्रः इति कृत्वा अपत्यम् इति कृत्वा तस्य पुनः प्रत्ययः। तर्हि एवं गच्छति चेत् एतस्य किं वदामः अवसानमेव न स्यात्। एतद् एकैकं गच्छति एव, कारणं तस्य सर्वस्यापि पुत्रः भवति, पौत्रः भवति, युवापत्यं भवति। एवमेवम् अनवस्थितिदोषः भवति तत्र। अर्थात् कदा अवगच्छति, यदा सप्तपीडी भवति इति उक्तं, सपिण्ड इति सप्त इति पश्यामः चेत् कियत् अग्रे गच्छति। अन्यथा शतपर्यन्तं गच्छामः चेत् तत्रापि अपत्यं द्विधा। एकं तु अस्माकं सामान्यधार्मिकग्रन्थेषु यदुक्तं पुत्रः इति अपत्यं, पुत्रः प्रपुत्रः प्रपौत्रः एवम् एकपरम्परा अपत्यम् इत्यस्य। शास्त्रे तु अपत्यम् इत्युक्ते गोत्रापत्यम् इत्यादि सर्वं भवति। गोत्रतः आरभ्य गोत्रापत्यम् इत्यादि अपत्यशब्दस्य किञ्चित् भिन्नं विवरणम्, अर्थात् अत्र पारिभाषिक अपत्यमस्ति। तर्हि एतस्य वस्तुतः अनवस्थितिः भवति, अर्थात् एतत् कुत्रापि न समापयति। तेन कारणेन आचार्यः तत्र उक्तवान् एको गोत्रे इति। एको गोत्रे इत्यस्य आशयः, तत्र गोत्रे एकस्मिन् गोत्रे किं भवति, एक एव प्रत्ययः स्यात्, एक एव अपत्यप्रत्ययः स्यात्। अर्थात् गोत्रापत्यम् इति गोत्रापत्यं ततः एक एव प्रत्ययः भवति, पुनः अग्रे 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 न भवति। एवं भिन्न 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 एवं न भवति इति तद् दर्शयितुम् आचार्यः, इत्युक्ते अयं नियमः, अर्थात् गोत्रापत्य शब्देभ्यः प्रत्ययः भवति चेत् एक एव प्रत्ययः भवति, पुनः वारं वारं प्रत्ययाः न भवन्ति इति। अर्थात् एकं तु गोत्रापत्यं, तदनन्तरं युवापत्यं, पुनः पञ्चपीडी अनन्तरमपि तदेव भवति, तत्र भेदः नास्ति। अन्यथा गार्ग्यायनायनायनायनायनायनायनायन इति चलति, कदा समापनं भवति, औपगवायन उपगवायनायनायनायनायनायनायन इति गच्छति। इञ् भवति फक् भवति, इञ् भवति फक् भवति, इञ् भवति फक् भवति, एवमेव चलति। एतत् कदा अवशिष्यते, कदा समाप्यते एतत्? कारणं एतद् यावत्पर्यन्तं सा परम्परा चलति तावत्पर्यन्तम् एतदेव चलति, तथा नास्ति। तत्र केवलः एकः नियमः क्रियते, तत्र प्रत्ययद्वयं पर्याप्तम्। एकं तु गोत्रापत्यम्, अन्यत् तु युवापत्यं, पर्याप्तं, तत्र सर्वम् अन्तर्भवति अग्रे इति आचार्यः तत्र नियमः कृतः। गोत्रे एक एव अपत्यप्रत्ययः भवति। एक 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 एकक्षणं क्षम्यताम्, अहम् आगच्छामि, एकक्षणम्। एवमस्ति,
शृणोति न? आम् श्रूयते? आम्, रैट्, ओके ओके। आम् तर्हि तत्र एवमस्ति, तत्र तद् दर्शयितुम् एकः श्लोकः तत्र कारिका दत्ता अस्ति। कारिका एवमस्ति: गोत्रे स्वैकोनसङ्ख्यानां प्रत्ययानां परम्परा यद्वा स्वद्विऊन अर्थात् द्विऊन स्वद्विऊन संख्येभ्यो अनिष्टोत्पत्ति प्रसज्यते। अपत्यं पितुरेव स्यात् ततः प्राचामपीति च मतभेदेन तद्वा अन्यै सूत्रमेतत् तथोत्तरम् इति। सूत्रमेतत् तथा उत्तरम्। उत्तरं सूत्रम् इत्युक्ते अग्रिमं सूत्रं। किं सूत्रम् अग्रिमम्? अग्रिमं सूत्रम् इत्युक्ते तत्र अस्ति किं किम् अस्ति भो? यूनियस्त्रियाम् इति सूत्रमस्ति खलु? यूनियस्त्रियाम् इति गोत्रे यूनियस्त्रियाम्, तत्र गोत्राद्यून्यस्त्रियाम् इति सूत्रमस्ति। अग्रिमं सूत्रं गोत्राद्यूनि अस्त्रियाम् इति सूत्रद्वयं किं वदति? एतद् किञ्चित् नियमरूपेण तत्र प्रतिपादयति। किमर्थम् इत्युक्ते सामान्यम् अत्यन्तसरलरूपेण वदामि। तत्र गोत्रे यदि गोत्रापत्यम् इति वयं स्वीकुर्मः, गोत्रम् इति वयं स्वीकुर्मः, गोत्रम् इत्युक्ते यदा सामान्यव्यवहारः, यदा पुत्रः पारिभाषिकी न, व्याकरणनियमानुसारं न। व्याकरणनियमानुसारं गोत्रम् इत्युक्ते द्वितीयपीढि पुत्रस्य पौत्रादारभ्य गोत्रम् इत्युच्यते। पौत्रादारभ्य गोत्रसंज्ञा भवति। पौत्रप्रभृति गोत्रम् इति अस्ति। तर्हि अत्र गोत्रे स्व एकोनसङ्ख्यानां प्रत्ययानां परम्परा। स्व अनन्तरं यदि शत एतत् पश्यामः चेत् किं भवति? स्व इति आत्मानं त्यक्त्वा यः मूलपुरुषः भवति तं त्यक्त्वा किं भवति? एकोनसङ्ख्यानां प्रत्ययानां परम्परा भवति। एकं त्यक्त्वा अन्य सर्वप्रत्ययः भवति। इत्युक्ते मूलपुरुषस्य प्रत्ययः न भवति, तस्य अपत्यम् इत्यारभ्य प्रत्ययानां परम्परा भवति। अण् इञ् फक् अण् इञ् फक् अण् इञ् फक् इति अत इञ् एवं प्रत्ययानां परम्परा भवति। कुत्र? सामान्यव्यवहारे यदा अपत्यन्तः आरभ्य। यद्वा गोत्रापत्यमिति वयं स्वीकुर्मः व्याकरणसम्प्रदायानुसारं, तर्हि द्विन्यूनसङ्ख्येभ्यो अनिष्टोत्पत्ति प्रसज्यते। अर्थात् तत्र तु किं भवति? साक्षात् अपत्यमिति अपेक्षया गोत्रापत्यतः आरभ्यते। गोत्रापत्यतः आरभ्यते तत्र न्यूनसङ्ख्याद्वयं भवति। अर्थात् स्वमूलपुरुषस्यापि न भवति, तदनन्तरस्यापि सामान्यतः न भवति, गोत्रापत्यतः आरम्भः भवति। तर्हि एवं तत्रापि बहु परम्परा किं भवति? अनिष्टोत्पत्ति प्रसज्येत। अनिष्टोत्पत्तिः, इष्टोत्पत्तिः न भवति, प्रत्ययानाम् अनिष्टोत्पत्तिः प्रसज्येत। तेन कारणेन तदनन्तरम् अपत्यं पितुरेव स्यात्। एकपक्षः किमस्ति? अपत्यं पितुरेव स्यात्, पुत्र एव अपत्यम् इति एकः पक्षः। अनन्तरं पौत्रादि अपत्यम् इति द्वितीयः पक्षः। तदेव तत्र अपत्यं पितुरेव स्यात्, पितुः अपत्यमेव स्यात्, ततः प्राचामपि इति, प्राचाम् अपि इति। तर्हि तत्र एवं पक्षद्वयं किं भवति? पुत्रः अपत्यम् इति एकः पक्षः, पौत्रादिभिः अपत्य है ये दूसरा पक्ष। एतस्य निवारणार्थं किं करणीयम्? अर्थात् एतद् अग्रे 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 एतद् भवति। प्राचामपि प्रायः भिन्नः, प्राचामपि च अप्राचामपि इति च अपत्यं पितुरेव स्यात्, ततः प्राचामपि इति च मतभेदेन वा तद्वा अन्यै। अर्थात् अत्र मतभेदेन एतद् पितुः अपत्यम् इति एकः पक्षः अथवा गोत्रापत्यम् इति अपरः पक्षः, एवं मतभेदेन वा अन्ये एवमेवम् अग्रे गच्छति चेत् तस्य कृते किम् आवश्यकम् इति उक्तं? सूत्रमेतत् तथोत्तरम्। अर्थात् एतत् सूत्रमपि आवश्यकं, तदर्थं तत्र परिहाराय अग्रिमसूत्रमपि आवश्यकम् इति एतस्याः कारिकायाः सामान्यः अर्थः। अर्थात् तत्र पक्षद्वयमस्ति। पिता पुत्रः पौत्रः इति एकः सामान्यसम्प्रदायः। पिता मूलपुरुषः, गोत्रं गोत्रापत्यं, तदनन्तरं युवापत्यम् इति अस्माकं पारिभाषिकी परम्परा।
उभयत्रापि किं भवति परम्परायां किं भवति प्रत्ययानां परम्परा प्रसज्येत प्रत्ययानां परम्परा प्रसज्येत चेत् तद् वस्तुतः अनिष्टोत्पत्तिः भवति तस्य निवारणाय एतत् सूत्रम् आवश्यकम् इति सामान्यतः एतस्य तस्यैव विवरणं किञ्चित् अग्रे उक्त्वा वयम् अग्रे गच्छामः पितुरेव अपत्यम् इति पक्षे पितुरेव इति अर्थात् पिता तस्यैव पुत्रः पितुः एव अपत्यम् इति पक्षे हि उपगोः तृतीये वाच्ये औपगवाद् इञ् स्यात् अर्थात् उपगोः तृतीये वाच्ये इति उपगु शब्दस्य अपत्यं पिता पुत्रः औपगवः उपगोः अपत्यम् औपगवः पुनः तस्य अपत्यं पौत्रः इत्युक्ते औपगव शब्दात् अत इञ् प्रत्ययः तर्हि किं भवति औपगवि इति भवति उपगोः अपत्यं किं भवति पश्यतु वन् उपगु द्वितीयः पिता पुत्रः अपत्यम् इत्यर्थे पितुः एव अपत्यम् अर्थात् पुत्रः इति अपत्यं सामान्यव्यवहारे लोकव्यवहारे अपत्यम् इत्युक्ते पिता पुत्रः इति अपत्यम् इति तर्हि तत्र किं भवति अण् प्रत्ययः भवति तर्हि औपगवानन्तरं पुनः तस्य पुत्रः इत्यर्थे अत इञ् तर्हि औपगवि तदनन्तरं पुनः तस्य पुत्रः इत्यर्थे चतुर्थे तु अथवा जीवज्येष्ठे अर्थात् पूर्वमुक्तं खलु जीवति ज्येष्ठे इत्यादि सूत्रमुक्तं जीवज्येष्ठे मृतवंशे वा औपगवेः युवापत्यम् इत्यर्थे फक् प्रत्ययः तर्हि औपगवि फक् तर्हि पुनः एवं किं भवति पुनः तस्य अग्रे इञ् भवति तदग्रे पुनः फक् भवति पुनः इञ् भवति पुनः फक् भवति इति इत्थं फगिनोः परम्परायाः मूलाद् इति प्रथमपुरुषात् आरभ्य प्रथमपुरुषे इति लट्लकारस्य प्रथमपुरुषः न प्रथमपुरुषः इत्युक्ते यः मूलपुरुषः फस्ट् स्टार्टिंग गर्गः अथवा उपगु प्रथमपुरुषात् शततमे गोत्रे यः फस्ट् वन् तदनन्तरं 100 शततमः तर्हि कति प्रत्ययाः भवन्ति 1900 प्रत्ययाः स्युः 1900 प्रत्ययाः स्युः राइट एकैकस्य प्रत्ययः भवति खलु एकः अस्ति मूलपुरुषः अनन्तरं शतगोत्रं तस्य जनरेशन् मध्ये शततम पीढी परम्परा तर्हि कति गोत्राः कति प्रत्ययः इञ् फक् इति चलति एवमेव प्रत्ययानामेव परम्परा भवति पितामही अनन्तरं पितामहादीनामपि मुख्यपक्षे तु तृतीये वाच्ये उपगोः अनाइष्टे सिद्धेऽपि अनन्तादीयपि प्राप्नोति तत्रापि अस्ति अर्थात् पितामहादीनामपि इति मुख्यपक्षे अर्थात् वैयाकरणपक्षे गोत्रतः आरम्भं कुर्मः पितामहः पिता पुत्रः गोत्रापत्यमिति तर्हि गोत्रापत्यतः भवति चेदपि तृतीये वाच्ये उपगोः अण् तृतीये वाच्ये इत्युक्ते गोत्रापत्यम् उपगु अण् तदनन्तरं किं भवति अण्णन्तात् पुनः इञ् तदनन्तरं पुनः चतुर्थे फक् एवं फगिनोः परम्परायां शततमे गोत्रे 98 अनिष्ट प्रत्ययाः स्युः अर्थात् गोत्रापत्यम् इति स्वीकुर्मः शास्त्रपरम्परायां वयं प्रथमापत्यं त्यजामः पौत्राद् वयम् आरम्भं कुर्मः अर्थात् सेकेण्ड् जनरेशन् तः स्वीकुर्मः शतपर्यन्तं कुर्मः चेत् 98 प्रत्ययाः भवन्ति सामान्यपरम्परायां वयं पिता पुत्रः इति वयं गणनां कुर्मः चेत् 100th पर्यन्तं 99 प्रत्ययाः भवन्ति शतपर्यन्तं पश्यामः चेत् किं कीदृश इञ् फक् इति प्रत्ययाः भवन्ति तर्हि तद् एवमेव वदति अतः नियमार्थमिदं सूत्रम् तत्र शत वा भवतु सहस्रं वा भवतु गोत्रापत्यम् इत्युक्ते एक एव प्रत्ययः भवति युवापत्यम् इत्यर्थेपि एक एव प्रत्ययः भवति तदुपि अन्य प्रत्ययाः एवम् एकैकस्य उपरि छात्राः इत्यादि अर्थे पुनः कदाचित् एक प्रत्ययः भवति यदा वयं दृष्टवन्तः यदा कात्यायनस्य छात्राः एतत् भिन्नं एवम् उत्तरसूत्रे अपि ऊह्यम् एष एव नियमः उत्तरसूत्रेपि अस्माभिः
ज्ञातव्यम् इति एषः विषयः। अत्र एकः नियमः कृतः, अत्र प्रत्ययद्वयमेव भवति। तेन कारणेन वयं रक्षिताः। अन्यथा पाणिनेः एतस्य वयं प्रक्रियां कर्तुम् उपविशामः चेत् भवता परीक्षायाम् एवं पृच्छति, गर्गस्य 88तम गोत्रापत्यस्य विवरणं लक्षणं करोतु इति। तर्हि भवता एक घण्टात्रयं तदेव उपविश्य लेखनीयं भवति। अर्थात् एक गर्ग्यायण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  इति गच्छति तत् समाप्तिरेव न भवति तस्य तदर्थमेव वस्तुतः अयं नियमः कृतः। सो अन्यथा गर्गायण गर्गायणि गर्गायणायणायण गर्गायण एवं चलति तत्। तर्हि तत्र नियमः कृतः। सो वयं रक्षिताः। गोत्राद्यूनि अस्त्रियाम् इति अग्रिमं सूत्रं। किं सूत्रमस्ति? गोत्रात् यूनि अस्त्रियाम् इति त्रिपदं सूत्रं। गोत्रात् यूनि अस्त्रियाम् सूत्रमत्र दृश्यते। गोत्रात् यूनि अस्त्रियाम्। येषां हस्ते पुस्तकं तु PDF तु सर्वेषां हस्ते भवति। एनिवे कस्यापि हस्ते नास्ति चेत् भवन्तः किञ्चित् सूत्रं लिखित्वा गोत्राद् यूनि अस्त्रियाम् इति त्रिपदं सूत्रम्। तत्र गर्गस्य एवमस्ति। तत्र ज्ञाप्रातिपदिकात् प्रत्ययः इत्यादिकम् अनुवर्तते। इदमपि नियमसूत्रमस्ति। एतस्यापि इति युवा इति संज्ञा तु न भवति अत्र। तदेव तत्र पश्यतु, स्त्रियां गोत्रत्वात् एक एव प्रत्ययः भवति। अत्र एक एव प्रत्ययः भवति इति अस्ति। स्त्रीवाच्ये युवा संज्ञा वर्जितमस्ति। तदेव अस्त्रियाम् इति उक्तम्। अस्त्रियाम् इत्युक्ते स्त्रियां तु न युवसंज्ञा। स्त्रीलिङ्गे युवसंज्ञा नास्ति। तदेव। तर्हि एकवारं पुनः पश्यामः। यूनि अपत्ये किं भवति? गोत्रप्रत्ययान्तादेव अपत्यप्रत्ययः भवति। तदनन्तरं पुनः अपत्यप्रत्ययः भवति। स्त्रियां तु न युवसंज्ञा इति उक्तं। तत् स्पष्टमस्ति। पूर्वोक्तविवरणेन सह एतदपि अस्माभिः पठनीयं। पश्यतु, तस्य उदाहरणं दर्शयति। गर्गस्य युवापत्यं गार्ग्यायणः। गर्गस्य युवापत्यं गार्ग्यायणः। तर्हि युवप्रत्ययः युवापत्यम् इति प्रत्ययः युवापत्यार्थे अस्मात् शब्दात् भवति, गोत्रप्रत्ययान्तात् भवति। गर्गाद् युवा प्रत्ययः न भवति। युवप्रत्ययः सर्वदा कस्मात् भवति इति वदति अत्र? गोत्रप्रत्ययान्तात् शब्दात् भवति। इत्युक्ते इदानीं गर्गस्य युवापत्यम् इत्यत्र युवापत्यप्रत्ययः गर्गशब्दाद् न भवति। कुतः भवति? गार्ग्यशब्दाद् भवति, गोत्रप्रत्ययान्ताद् भवति इति अत्र नियमः क्रियते। उच्यते गर्गस्य युवापत्यमिति, परन्तु प्रत्ययः तु प्रातिपदिकं तु गर्गः न स्यात्, प्रकृतिः तु गार्ग्यः स्यात्। वदति गर्गस्य युवापत्यमिति, गार्ग्यस्य युवापत्यमिति न वदति। गर्गस्य युवापत्यमस्ति इत्युक्ते गर्गा चतुर्थपीढी, गार्ग्या चतुर्थपीढी नास्ति, गर्गा चतुर्थपीढी। तेन कारणेन गर्गस्यैव युवापत्यमस्ति। परन्तु गर्गस्य युवापत्यम् इत्यर्थे गर्गशब्दाद् युवापत्यप्रत्ययः न भवति, गार्ग्यशब्दाद् भवति इति तस्य आशयः। तदेव गर्गस्य युवापत्यं गार्ग्यायणः इति। सो पश्यतु, तत्र गर्गस्य गोत्रं गार्ग्यः, गर्गस्य तृतीयः गर्गादिभ्यः इति गोत्रे यज्ञ। एतत् सर्वम् अस्माभिः दृष्टमस्ति पूर्वं। गर्गादिभ्यः इति गोत्रे यज्ञ। गार्ग्यस्य तृतीयः सः गर्गस्य पञ्चमः युवापत्यं। तस्मिन्
गर्ग्यशब्दात् गोत्रामध्ये यञ्जञोश्च इति गार्ग्य यञ्जञोश्च इति सूत्रेण फक् प्रत्ययः गार्ग्यायणः इति रूपीयते। अस्तु एवं सामान्यतः एवमस्ति। तर्हि तावदेव वक्तव्यमस्ति। स्त्रियां तु गार्ग्यायणः इति विवरणं मया पूर्वं कृतमस्ति इति कृत्वा तस्मिन् विषये इदानीम् अहं न वदामि। गार्ग्यायण प्रक्रियां वयं तु जानीमः। तत्र यञ्जञोश्च इति पक् प्रत्ययः भवति, पक् प्रत्ययः भूत्वा आयनादेशः भवति, तर्हि गार्ग्य आयन यस्य इति च इति अकारलोपः भवति, गार्ग्यायण इति भवति। गार्ग्यायण इति भवति। तत्र तेन तत्र किं भवति, स्त्रियां गोत्रत्वाद् एक एव प्रत्ययः भवति इति तदपि उक्तम्। अर्थात् स्त्रीतो विवक्षाया एक एव प्रत्ययः भवति इत्यपि उक्तम्। अस्तु, तत्र केषाञ्चन मतमस्ति, अत्र स्त्री प्रत्ययस्य युवसंज्ञा नास्ति इति, तत्र अस्त्रियाम् इति योगविभागः क्रियते इत्यपि एकः पक्षः अस्ति। तत्र स्त्रियां तु न युवसंज्ञा इति अस्ति। इह अस्त्रियाम् इति योगो विभज्यते इति, अर्थात् पूर्वसूत्रस्य भागद्वयं करोति इति केषाञ्चन मतं। गोत्राद् यूनि अस्त्रियाम् इति सूत्रस्य अस्त्रियाम् इति योगः विभज्यते, सूत्रविभागः क्रियते इति। सूत्रविभागं कृत्वा तत्र यूनि इति अनुवृत्य किं भवति, उभयमपि प्रथमया तथा च स्त्री उक्तयुवसंज्ञका न इति फलितम् इति तत्र विवरणमस्ति। पश्यतु कथं। स्त्रियां तु इह अस्त्रियामिति योगो विभज्यते, यूनि इति अनुवर्तते, उभयमपि प्रथमया विपरिणम्यते। इत्युक्ते स्त्रियाम् अस्त्रियाम् इत्यपि प्रथमया विपरिणम्यते, यूनि इत्यपि प्रथमया विपरिणम्यते, तथा च स्त्री उक्तयुवसंज्ञका न इति फलितम् इति अर्थः। अधिकं तत्र चिन्तनं करणीयम्। अस्तु, तावत् पर्याप्तम्। अग्रिमं सूत्रं पश्यामः। अत इञ् इति सूत्रम्। एतत् बहु अत्यन्तसामान्यं सूत्रं। ह्रस्व अकारान्तः अत इति भवन्तः जानन्ति। ये व्याकरणेतरछात्राः अत्र भवन्ति तेषां ज्ञानाय वदामि। यत्र वर्णेन सह तकारः क्रियते चेत् तस्य कालस्य ग्रहणं करणीयं। यदि ह्रस्व अकारेण सह तकारः उच्चारितः चेत् ह्रस्व अकारस्य ग्रहणं करणीयम्। इत्युक्ते अत इत्युक्ते ह्रस्व अकारान्त शब्दः इत्यर्थः। अदन्तम्, अदन्तम् इत्युक्ते कः अर्थः, ह्रस्व अकारान्त शब्दः इत्यर्थः। अदन्त शब्दस्य ह्रस्व अकारान्त शब्दः इत्यर्थः। तर्हि तत्र अदन्तं यत् प्रातिपदिकं तत्प्रकृतिकात् षष्ठ्यन्तात्, षष्ठ्यन्तात् तत्प्रकृतिकात्, षष्ठ्यन्तात् तत्प्रकृतिकात् इत्युक्ते षष्ठ्यन्तशब्दः भवति। वयं जानीमः, एतत् सर्वं वयं पूर्वं बहुवारं चर्चितवन्तः। अत्र कथितप्रकरणे षष्ठ्यन्तशब्दाः एव भवन्ति। यदा उपगोः अपत्यं वा, गर्गस्य अपत्यं वा, गार्ग्यायणस्य अपत्यं वा, सर्वत्र षष्ठ्यन्तात् तत्प्रातिपदिकात्। अर्थात् यः षष्ठ्यन्तशब्दः, षष्ठ्यन्तशब्दात् प्रत्ययः न भवति। यदा गर्गस्य अपत्यम् इत्यर्थे गर्गस्य इति शब्दात् प्रत्ययः न भवति, तस्य प्रकृतेः भवति। इत्युक्ते गर्ग इति प्रकृतेः भवति, प्रातिपदिकात् भवति इत्यर्थः। इति इञ् स्यात् अपत्ये अर्थे। अर्थात् बहु सामान्यं सूत्रं। तथापि प्राग्दिव्यतो अण् इति सूत्रस्य अपवादसूत्रमस्ति एतत्। तथा बहु बहु सर्व अकारान्तशब्दाः बहवः सन्ति इति कृत्वा अत्यधिकपदानि किं भवति, अकारान्तपदानि भवन्ति भाषायाम्। अन्यपदापेक्षया अकारान्तशब्दानां संख्या बहु अधिका अस्ति। सो वयं पश्यामः एतत् सूत्रं। तत्र किं किम् अनुवर्तनीयमस्ति वा किमपि इति पश्यतु एकवारम्। अत इञ् इति सूत्रं। तस्यापत्यम् इति तत्र तस्य अधिकारः भवति, तस्यापत्यम् इति भवति, तद्धिताः इति भवति, ज्ञाप्रातिपदिकात् इति भवति, प्रत्ययः परस्य इति भवति, विधिसूत्रमस्ति। तर्हि सूत्रार्थः कः अस्ति? सूत्रार्थः एकवारं पठतु। अदन्तं यद् प्रातिपदिकं तत्प्रकृतिकात्, अदन्तं यत् प्रातिपदिकं तत्प्रकृतिकात् षष्ठ्यन्तात्
किं भवति षष्ट्यन्तात् इञ् स्यात् षष्ट्यन्तात् इञ् स्यात् अपत्ये अर्थे इञ् स्यात् षष्ट्यन्त समर्थ अकारान्त प्रातिपदिकात् अपत्ये अर्थे इञ् प्रत्ययः स्यात् इति सामान्यरूपेण अर्थः किमस्ति एकवारं पुनः वदामि षष्ठ्यन्त समर्थ शब्दात् षष्ठ्यन्त समर्थ अकारान्त प्रातिपदिकात् इत्यर्थः किं किमस्ति षष्ठ्यन्त समर्थ अकारान्त प्रातिपदिकात् अपत्ये अर्थे इञ् प्रत्ययः स्यात् प्रक्रियां भवन्तः पश्यन्तु एकवारं कथमस्ति प्रक्रिया भवतु किं भवति विग्रहवाक्यं किं भवति दाक्षिः इति उदाहरणं दाक्षिः इति उदाहरणं दाक्षिः इति श्रुत्वा किं दाक्षिः इति पुल्लिङ्गशब्दः अस्ति कथं भवति तस्य विग्रहवाक्यं किमस्ति दक्षस्य अपत्यम् इति अरे द्वित्रिछात्राः तु मिनिमं तद् मैक् आन् कृत्वा स्थापयन्तु किञ्चित् एक वर्गस्य फील् अहं प्राप्नोमि अन्यथा केवलं दृष्ट्वा वदामि यदि येषां गृहे अधिकध्वनिः नास्ति ते कृपया भवन्तः मैक् आन् स्थापयन्तु चिन्ता नास्ति मम अल्पध्वनिः अहं सहि चिन्ता न तथापि मम किञ्चित् आनन्दः अस्ति तत्र भवतः मुखात् किमपि निस्सरति तर्हि आनन्दः तो आप भवन्तः अपि तर्हि एतस्य विग्रहवाक्यं किमस्ति दाक्षी इत्यस्य दक्षस्य अपत्यं दाक्षिः दक्षस्य अपत्यं पुमान् दक्षस्य अपत्यम् इति दाक्षिः मूलशब्दः दक्षशब्दः मूलशब्दः दक्ष प्रातिपदिकं दक्ष इति प्रातिपदिकं दक्ष इति प्रातिपदिकात् दक्ष इति प्रातिपदिकात् अत इञ् इति सूत्रेण इञ् प्रत्ययः तर्हि दक्ष इञ् ञकारस्य लोपः इत्संज्ञालोपः ञकारस्य इत्संज्ञालोपः दक्ष इ दक्ष इ ञकारः इत्तस्ति इति कृत्वा तर्हि दाक्ष दाक्ष इ यस्य इति च इति सूत्रेण दाक्ष शब्दस्य अकारस्य लोपः तर्हि दाक्ष इति जाते दाक्ष इ इति जाते मिलित्वा दाक्षि इति दाक्षि तस्मात् पुनः प्रातिपदिकसंज्ञा कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञा तदनन्तरं पुनः प्रथमा एकवचने सुप्रभुत्वे द्वित्वे विसर्गे दाक्षिः इति रूपं दाक्षिः इति रूपम् एवम् अन्य अकारान्त शब्दानामपि द्रष्टव्यम् अकारान्त इत्युक्ते ह्रस्व अकारान्त शब्दानाम् एवं द्रष्टव्यम् अग्रिमं बाह्वादिभ्यश्च सूत्रमस्ति बाह्वादिभ्यश्च बाह्वादिगणः द्रष्टव्यः बाह्वादिगणः बाह्वादिगणे पठितशब्दाः भवन्ति तेभ्यः शब्देभ्यः किं भवति बाह्वादिगणः तत्र केनापि गणपाठे गणपाठं स्वीकृत्य तत्र गणे स्थापयतु अस्माकमपि गणपाठे स्थापयतु तत्र बाह्वादिगणः इति अस्ति बहवः शब्दाः सन्ति तत्र अहम् इदानीं तद् भवतां पुस्तके स्यात् बाह्वादिभ्यश्च बहवः शब्दाः सन्ति तत्र बाहु उपवाकु निवाकु शिवाकु वटाकु उपनिन्दु वृषली विकला चूडा वलागा मूषिका कुशला वगला ध्रुवका एवं बहु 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 तत्र शब्दाः सन्ति गणपाठे वयं स्थापयामः कोऽपि स्थापयेत् चिन्तयामि अहं तर्हि बाह्वादिगणपठितशब्देभ्यः इदानीम् अस्माकम् एतद् कट् भवति इति मन्ये
एकनिमेषः एव दृश्यते अत्र अस्तु बाह्वादिगणे पठितशब्देभ्यः किं भवति तत्र किं किम् अनुवर्तते इञ् इति अनुवर्तते इञ् इति अनुवृत्तिः अस्ति तत्र इञ् इति तत्र अनुवर्तते पुनः किमस्ति अपत्ये इञ् इति शेषः इत्युक्ते पूर्वसूत्रादि इञ् इति अत्र अनुवर्तते तर्हि किं भवति अत्र बाह्वादिगणपठितशब्देभ्यः सूत्रार्थमेवं